ॐ पुरुषस्य विद्मसहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयात्। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दिः प्रचोदयात्। तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात्। तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात्। वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात्। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। वज्रणकाय विद्महे तीक्ष्णदग्गष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात्। भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्। वैश्वानराय विद्महे लालीलाय धीमहि तन्नो अग्निः प्रचोदयात्। कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्। सहस्रपरमा देवी शतमूला शताङ्कुरा सर्वगं हरतु मे पापं दूर्वादु स्वप्रनाशनी। काण्डात् काण्डात् प्ररोहन्ति परुषः परुषः परि येवानो दूर्वे प्रतनु सहस्रेण शतेन च। या शतेन प्रतनोषि सहस्रेण विरोहसि तस्यास्ते देवीष्टके विधेम हविषा भजम्। अश्वक्रान्ते रथक्रान्ते विष्णुक्रान्ते वसुन्धरा शिरसा धारयिष्यामि रक्षस्व मां पदे पदे। भूमिर्धेनुद्धरणी लोकधारिणी उद्धृता शिवराजेन कृष्णेन शतबाहुना। मृत्तिके हन मे पापं यन्मया दुष्कृतं कृतं। मृत्तिके ब्रह्मदत्तासि काश्यपेनाभिमन्त्रिता। मृत्तिके देहि मे पुष्टिं त्वयि सर्वं प्रतिष्ठितम्। मृत्तिके प्रतिष्ठिते सर्वं तन्मे निर्नुद मृत्तिके। तया हतेन पापेन गच्छामि परमां गतिम्। यत इन्द्र भजामहे ततो नो अभयं कृधि। मघवं जग्धितवतन्न ऊतये विद्विषो विमृधो जहि। स्वस्तिदा विषस्पतिर्वृत्रः विमृधो वशी। वृषेन्द्रः पुरयेतु नः स्वस्तिदा अभयङ्करः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः। स्वस्ति नस्ताक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। आपान्तमन्यस्त्रिफलप्रभर्माधुरिष्यमि वाञ्छरुमागं रजीषी। सोमो विश्वान्यतसावनादिनार्वागिन्द्रं प्रथमानानि देभुः। ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विषीपतः सुरुचो वेन आवः। स बुद्धिजा उपमा अस्य भिष्ठा सतश्च योनिमसतश्च विवः। योना पृथिवी भवानक्षराधिवेशनी यच्छानः शर्म सप्रथाः। गन्धद्वारान्दुराधर्षान् नित्यपुष्टाङ्करेषिणीम्। ईश्वरीगं सर्वभूतानां ताभिहो बह्वये श्रियम्। श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु
विष्णुमुखा वै देवाश्छन्दोभिरिमान् लोकाननपजय्यमभ्यजयन् महागम्येन्द्रो वज्रबाहुः षोडशी शर्म यच्छतु स्वस्ति नो भगवा करोतु हन्तु पाप्मानैयोऽस्मान् वेष्टि सोमानग्रस्वरणम् कृणुहि ब्रह्मणस्पते कक्षीवन्तम् य औषिजम् शरीरम् यज्ञशबलम् कुसीदम् तस्मिन् सीदतु योऽस्मान् द्वेष्टि चरणम् पवित्रम् विततम् पुराणम् येन भूतस्तरति दुष्कृतानि तेन पवित्रेण शुद्धेन भूतानि पाप्मानमरातिन्तरेमा